छात्रा राधिका काबरा अस्मि। सर्वप्रथम वीणा वादिनी सरस्वती मात्रम नत्वा गुरुजनेभ्यः मुख्य अतिथि महोदयाय, विशिष्ट अतिथि महोदयाय, सचिव महोदयाय सादरं नमः। सर्वेभ्यो मम सहचरीभ्यो विद्यार्थीभ्यो गणतंत्र दिवस शुभकामनया सह सुप्रभातम्। सर्वविदितम् अस्ति यत् अद्य दिने वयं गणतंत्र समारोहे एकत्रिता। गणानां समूह इति गणतंत्र, अर्थात् अस्माकं भारते जनानां शासनम् अस्ति, न तु को अपि परम्परागत शासकस्य। अस्माकं राष्ट्रपति निर्वाचिता भवति इति मुख्यार्थे। अद्य दिने प्रतीता भवति अस्माकं राष्ट्राय, एकताया, संगठनस्य, सौहार्दस्य, भ्रातृभावस्य महती आवश्यकता। किन्तु सर्वप्रथम सर्वोपरिचय आवश्यकता अस्ति शिक्षाया संस्कारस्य च। यदि सर्वे जनाः शिक्षा संस्कारयुक्ता भविष्यन्ति तर्हि अस्माकं राष्ट्रः स्वतः एव प्रगति करिष्यति, पुनः विश्वगुरु इति उपाधि प्राप्यसि। अतः अहं निवेदयामि सर्वे शिक्षा संस्कारान् च प्राप्तुं प्रवृत्ता भवेयुः। अधुना सर्वे भवन्तु सुखिनः इति भावनया सह स्वस्थानं प्राप्नोमि। जयतु भारतं, जयतु संस्कृतम्।